श्रीवादि चानल् प्रेक्षक महाशैलक स्वागतं श्री हयग्रीव अष्टोत्तरशतनामावली ॐ हयग्रीवाय नमः ॐ महाविष्णवे नमः ॐ केशवाय नमः ॐ मधुसूदनाय नमः ॐ गोविन्दाय नमः ॐ पुण्डरीकाक्षाय नमः ॐ विष्णवे नमः ॐ विश्वम्बराय नमः ॐ हरये नमः ॐ आदित्याय नमः सर्ववागीशाय नमः ॐ सर्वधाराय नमः ॐ सनातनाय नमः ॐ निराधाराय नमः ॐ निराकाराय नमः ॐ निरीशाय नमः पद्रवाय नमः ॐ निरञ्जनाय नमः ॐ निष्कलङ्काय नमः ॐ नित्यतृप्ताय नमः ॐ निरामयाय नमः ॐ चिदानन्दमयाय नमः साक्षिणे नमः ॐ शरण्याय नमः ॐ सर्वदायकाय नमः ॐ श्रीमते नमः ॐ लोकत्रयाधीशाय नमः ॐ शिवाय नमः ॐ सारस्वतप्रदाय नमः ॐ वेदोद्धर्त्रे नमः ॐ वेदनिधये नमः ॐ वेदवेद्याय नमः ॐ पुरातनाय नमः ॐ पूर्णाय नमः ॐ पुरयित्रे नमः ॐ पुण्याय नमः ॐ पुण्यकीर्तये नमः ॐ परात्पराय नमः ॐ परमात्मने नमः ॐ परस्मै ज्योतिषे नमः ॐ परेशाय नमः ॐ पारगाय नमः ॐ पराय नमः ॐ सर्ववेदात्मकाय नमः ॐ विदुषे नमः ॐ वेदवेदाङ्गपारगाय नमः ॐ सकलोपनिषद्वेद्याय नमः ॐ निष्कलाय नमः ॐ सर्वशास्त्रकृते नमः ॐ अक्षमालाज्ञानमुद्राय युक्तहस्ताय नमः ॐ वरदाय नमः ॐ वरप्रदाय नमः ॐ पुराणपुरुषाय नमः ॐ श्रेष्ठाय नमः ॐ शरण्याय नमः ॐ परमेश्वराय नमः ॐ शान्ताय नमः ॐ दान्ताय नमः ॐ जितक्रोधाय नमः ॐ जितामित्राय नमः ॐ जगन्मयाय नमः ॐ जन्ममृत्युहराय नमः ॐ जीवाय नमः ॐ जयधाय नमः ॐ जाड्यनाशनाय नमः ॐ जपप्रियाय नमः ॐ जपस्तुत्याय नमः ॐ जपकृते नमः ॐ प्रियकृते नमः विभवे नमः ॐ विमलाय नमः ॐ विश्वरूपाय नमः ॐ विश्वगोत्रे नमः ॐ विधिस्तुताय नमः विधिविष्णुशिवस्तुत्याय नमः ॐ शान्तिदाय नमः ॐ क्षान्तिकारकाय नमः ॐ श्रेयप्रदाय नमः ॐ श्रुतिमयाय नमः श्रेयसाम्पतये नमः ॐ ईश्वराय नमः ॐ अच्युताय नमः ॐ अनन्तरूपाय नमः ॐ प्राणदाय नमः ॐ पृथिवीपतये नमः अव्यक्ताय नमः ॐ व्यक्तरूपाय नमः ॐ सर्वसाक्षिणे नमः ॐ तमोहराय नमः ॐ अज्ञाननाशकाय नमः निने नमः ॐ पूर्णचन्द्रसमप्रभाय नमः ॐ ज्ञानदाय नमः ॐ वाक्पतये नमः ॐ योगिने नमः ॐ योगीशाय नमः सर्वकामदाय नमः ॐ महायोगिने नमः ॐ महामौनिने नमः ॐ मौनीषाय नमः ॐ श्रेयसान्निधये नमः ॐ हंसाय नमः ॐ परमहंसाय नमः ॐ विश्वगोप्त्रे नमः ॐ विराजे नमः ॐ स्वराजे नमः ॐ शुद्धस्फटिकसङ्काशाय नमः ॐ जटामण्डलसंयुताय नमः ॐ आदिमध्यान्तरहिताय नमः ॐ सर्ववागीश्वरेश्वराय नमः ॐ प्रणवोद्गीतरूपाय नमः ॐ वेदाहरणकर्मकृते नमः శ్రీ హయగ్రీవ అష్టోత్తర శతనామావళి సంపూర్ణం ఈ వీడియో గనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి అలాగే మీ వాల్యుబుల్ కామెంట్స్ ని యూట్యూబ్ కామెంట్ బాక్స్ ద్వారా తప్పకుండా మాకు తెలియజేయండి